श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। वटसावित्री स्तोत्रम्। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षात् सूत्रकमण्डलुम् वामोत्सङ्गता तस्य सावित्री ब्राह्मणप्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धर वरानने। यन्मया दुष्कृतं सर्व कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वमवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्राह्मणप्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षात् सूत्रकमण्डलुम् वामोत्सङ्गता तस्य सावित्री ब्राह्मणप्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धर वरानने। यन्मया दुष्कृतं सर्व कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वमवेधव्यं च देवि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्राह्मणप्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजे। त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षात् सूत्रकमण्डलुम्। वामोत्सङ्गता तस्य सावित्री ब्राह्मणप्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धर वरानने। यन्मया दुष्कृतं सर्व कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वमवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्राह्मणप्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षात् सूत्रकमण्डलुम्। वामोत्सङ्गता तस्य सावित्री ब्राह्मणप्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धर वरानने। यन्मया दुष्कृतं सर्व कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वमवेधव्यं च देवि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्राह्मणप्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षात् सूत्रकमण्डलुम् वामोत्सङ्गता तस्य सावित्री ब्राह्मणप्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धर वरानने। यन्मया दुष्कृतं सर्व कृतं जन्म सतैरपि भस्मीभवतु तत्सर्व मवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्राह्मणप्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षात् सूत्रकमण्डलुम् वामोत्सङ्गता तस्य सावित्री ब्राह्मणप्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धर वरानने। यन्मया दुष्कृतं सर्व कृतं जन्म सतैरपि भस्मीभवतु तत्सर्व मवेधव्यं च देवि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्राह्मणप्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षात् सूत्रकमण्डलुम्। वामोत्सङ्गता तस्य सावित्री ब्राह्मणप्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धर वरानने। यन्मया दुष्कृतं सर्व कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वमवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्राह्मणप्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षात् सूत्रकमण्डलुम्। वामोत्सङ्गता तस्य सावित्री ब्राह्मणप्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धर वरानने। यन्मया दुष्कृतं सर्व कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वमवेधव्यं च देवि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्राह्मणप्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षात् सूत्रकमण्डलुम्। वामोत्सङ्गता तस्य सावित्री ब्राह्मणप्रिया। आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी। तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले। त्वमेव च जगन्मातस्त्वमुद्धर वरानने। यन्मया दुष्कृतं सर्वकृतं जन्म सतैरपि भस्मीभवतु तत्सर्वमवैधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्राह्मणप्रिये। पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने। मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षात् सूत्रकमण्डलुम्। वामोत्सङ्गता तस्य सावित्री ब्राह्मणप्रिया। आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी। तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले। त्वमेव च जगन्मातस्त्वमुद्धर वरानने। यन्मया दुष्कृतं सर्वकृतं जन्म सतैरपि भस्मीभवतु तत्सर्वमवैधव्यं च देवि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्राह्मणप्रिये। पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने। मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षात् सूत्रकमण्डलुम्। वामोत्सङ्गता तस्य सावित्री ब्राह्मणप्रिया। आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्व कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वमवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्राह्मणप्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षात् सूत्रकमण्डलुम्। वामोत्सङ्गता तस्य सावित्री ब्राह्मणप्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्व कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वमवेधव्यं च देवि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्राह्मणप्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षात् सूत्रकमण्डलुम्। वामोत्सङ्गता तस्य सावित्री ब्राह्मणप्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां। भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी। तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धर वरानने। यन्मया दुष्कृतं सर्व कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वमवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्राह्मणप्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षात् सूत्रकमण्डलुम्। वामोत्सङ्गता तस्य सावित्री ब्राह्मणप्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी। तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धर वरानने। यन्मया दुष्कृतं सर्व कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वमवेधव्यं च देवि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्राह्मणप्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण।